श्रेयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरि ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता ह्या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहित प्रज्ञानघन प्रत्यगर्थो ब्रह्मैवाहमस्मि। स्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। द्वितीय ब्राह्मणम् आरभ्यते। इदं कूर्च ब्राह्मणम् इत्युच्यते। इदानीं द्वितीय कूर्च ब्राह्मणे अयं विषयः वर्तते। याज्ञवल्क्यः जनकसन्दर्शनार्थम् आगतः कदाचित्। यदा याज्ञवल्क्यः जनकसन्दर्शनार्थम् आगतः विदेहाधिपतिः यः जनकमहाराजः सः उन्नतस्थाने आसीत्। महाराजः खलु उन्नतस्थाने आसीत्। परन्तु याज्ञवल्क्यं दृष्ट्वा उन्नतादपि आसनात् उत्थाय याज्ञवल्क्यं समीप्य पादयोः नमस्कारं कृत्वा बहु स्तुत्यादिकं कृत्वा अर्घ्यादिकं च दत्त्वा हे याज्ञवल्क्य भवन्तः विशेषज्ञानसम्पन्नाः सन्ति, मां शिष्यत्वेन स्वीकुर्वन्तु, परिग्रहं कुर्वन्तु, शिष्यत्वेन स्वीकुर्वन्तु इति प्रार्थितः। तदा याज्ञवल्क्यः वदति, हे राजन्, त्वं वेदाध्ययनसम्पन्नोऽसि, केवलं वेदाध्ययनसम्पन्न एव न, वेदार्थमपि सम्यक् जानासि, ब्रह्मोपासनमपि सम्यक् कृतवान् असि, हिरण्यगर्भोपासन प्रभृति परब्रह्मापि सम्यक् जानासि, तदपेक्षया विभूतिसम्पन्नोऽसि, तव अष्टसिद्धिरुच्यते खलु, अष्टसिद्धिनौ के दाता, विभूतिसम्पन्नोऽसि, तथापि परब्रह्माद्युपासनमपि करोषि, तथापि अयं विशेषः परब्रह्म ज्ञातुं जिज्ञाससे, परब्रह्म तत्त्वम् आत्मतत्त्वं ज्ञातव्यमिति उत्सहसे, तदत्यन्तम् आश्चर्यकरमस्ति विशेषः। अत एव भवान् भयग्रस्तोऽसि इति उक्तवान्। अयं विशेषः। सः किं वदति, पश्यन्तु, सः विभूतिसम्पन्नः, हिरण्यगर्भादिब्रह्मोपासनमपि करोति, वेदाध्ययनसम्पन्नः, वेदार्थवेत्ता च, तथापि तस्य किञ्चित् भयं वर्तते। कुतः? तस्य आत्मज्ञानं नास्ति। द्वितीयाद्वै खलु भयं भवति, द्वितीयाद्वै भयं भवति। अतः भयग्रस्तोऽसि, अतएव परमात्मानं ज्ञातुम् इच्छति। भवन्तं भयं कस्य अस्ति महोदय आचार्य? भयं कस्य अस्ति? कूर्चस्य? कूर्चस्य न, जनकस्य। तदा याज्ञवल्क्यः जनकं प्रति वदति, परब्रह्म जिज्ञाससि परमात्मानं जिज्ञाससे, यतः त्वयि जिज्ञासा वर्तते अतः भयमपि वर्तते। कुतः भयं भवति? यस्य जिज्ञासा भवति तस्य भयं भवति वा? न भवति खलु। भवति। यत्र सद्वितीयम् अस्ति तत्र भयं भवत्येव। अभयं न प्राप्तोऽसि इत्यर्थः। यत्र परमात्मभावं प्राप्नोति सः अभयं प्राप्नोति। इदानीं परमात्मभावो नास्ति, अतः भयमेव अस्ति इति। तादृशं त्वाम् एकं प्रश्नं पृच्छामि। किम्? अयं मनुष्यः, अयं शरीरे भवः यः शारीरः देहपतनानन्तरं कुत्र गच्छति, क्व गच्छति?
शरीरपतनानन्तरं जीवः शरीरे यः वर्तते सः कुत्र गच्छति इति याज्ञवल्क्यः जनकं पर्यपृच्छत्। तानि वाक्यानि तत्र अनेकान् प्रश्नान् पृच्छति। अस्य सर्वस्यापि अयम् अभिप्रायः, जीवः कुत्र गच्छति, मरणानन्तरं प्रेत्य कुत्र गच्छति इति पृष्टे किञ्चित् श्रुत्वा जनकः वदति, अहं न जानामि, त्वमेव वद इति पृष्टे तदा तर्हि भवान् न जानासि खलु, तर्हि तव मरणानन्तरं जीवः कुत्र गच्छति इति तादृशं जीवस्य गम्यस्थानम् अहं वक्ष्यामि इत्यारभ्य याज्ञवल्क्यः उपदेशम् आरभते। तदा याज्ञवल्क्यः यत् तत्र प्रसिद्धं खलु माण्डूक्योपनिषदि यः चतुर्धा विभागः कृतः सः विश्वतेजस प्राज्ञ आत्मविज्ञान आत्मस्वरूप विवरण पूर्वक तुरीय ब्रह्मस्वरूप बोधनार्थम् उपदेशम् आरब्धवान्। विश्वतेजस प्राज्ञ तुरीय भेदेन माण्डूक्योपनिषदि श्रुत्या एव विभागः कृतः। माण्डूक्योपनिषत् पठिता वा? आम्। शान्तं शिवम् अद्वैतं चतुर्थं मन्यते स आत्मा। विश्वं नाम किं? विश्वं तेजसं प्राज्ञं। तत्र अध्यात्म आध्यात्मिक अधिदैवत भेदेन विभागः कृतः। स्मर्यते वा? श्रुतावेव? आम्। अस्य विश्वमिति नाम अधिदैवतं रूपं किं? विश्वस्य विराट्। विराट् विराट्। तैजसस्य अधिदैवतं रूपं किम्? ईश्वरः। ईश्वरः भवतु। इदानीं तदा तत्र यया प्रक्रियया माण्डूक्योपनिषदि यथा विश्व तैजस प्राज्ञ अत्र आत्मविज्ञानं तुरीयम् इत्युक्ते तत्र शब्दप्रयोगः कृतः। अत्र तु उपदेशकाले अनेन आत्मविज्ञान आत्मस्वरूपं चतुर्थम् आत्मविज्ञानं तुरीयं तदेव आत्मविज्ञान आत्मस्वरूपम् इति तस्य विभागः कृतः तुरीयस्य। एवं तयोः अधिदैवत आध्यात्मिक अधिदैवत भेद प्रदर्शन पुरस्सरं स्वरूपबोधः यथा भवति तथा उपदिदेश याज्ञवल्क्यः कं प्रति? जनकं प्रति। इदानीं तत्र किञ्चित् विवरणं करोति। जीवाः ये सन्ति, जीवानां जीवस्य लक्षणं वेदान्तपरिभाषायां किम् उक्तम्? जाग्रत् स्वप्न सुषुप्त्यवस्था जीवाः। अवस्थात्रयवत्वमेव जीवस्य जीवत्वं नाम खलु। जीवाः जाग्रत् स्वप्न सुषुप्ति इति त्रिषु ये अवस्थात्रयं यद् अवस्थात्रयं वर्तते तासु अवस्थासु अभिमानवन्तो भवन्ति। इदं भवतां ज्ञातमेव। जीवानाम् ईश्वरस्य छायामात्रमपि जीवः इति उच्यते खलु। मास्तु मास्तु, प्रकृते नास्ति। ईश्वरस्य छाया आभास एव तु इति, ईश्वरस्य न, परमात्मनः आभासः। आभासो नाम न छाया, आभासो नाम भ्रममात्रम्। छायाशब्देन व्यवहृतः तत्र छायाशब्दस्य लोकप्रसिद्धछाया न, आभास एव तु इति ब्रह्मसूत्रमेव वर्तते। अंशाधिकरणे आभास एव तु इति एकं सूत्रं वर्तते। आभासो नाम जीवस्य दर्पणे साक्षात् चेतन चैतन्य प्रतिफलनम् आत्मनि, तस्य आत्मैव खलु चैतन्यम्, तस्य प्रतिफलनम् अन्तःकरणे जातम्। दर्पणे प्रतिफलनं जातं चेत् दर्पणे इदानीं सूर्यस्य प्रतिमा वर्तते, सूर्यस्य प्रतिमा दर्पणे प्रतिफलितं चेदपि प्रकाशते। तद्वत् अन्तःकरणे प्रकाशित चैतन्यमपि दर्पणे प्रतिबिम्बित चैतन्यवत् सूर्य प्रतिबिम्बवत् इत्यभिप्रायेण इत्येतावत् मात्रेण छायाशब्दव्यवहारः। छाया इति एकः पुरुषः तस्य छाया इति न, प्रतिफलनं स्वीकृत्य छायाशब्देन व्यवहारः। छायाशब्दस्य अन्योपि अर्थः अमुख्यः इत्यर्थः, अनुसारी, तदनुसारित्वं भवतु। जीवाः जाग्रत् स्वप्न सुषुप्तिः इति अवस्थात्रया यानि यद् अवस्थात्रयं वर्तते तेषु तिसृषु अवस्थासु खलु, तासु त्रिषु अवस्थासु अभिमानवन्तः इति। तं जीवात्मानमेव जाग्रदवस्थायां विश्वः इति, स्वप्नावस्थायां तैजसः इति, सुषुप्त्यवस्थायां प्राज्ञः इति च व्यवहरन्ति खलु। सः यः जीवः अवस्थात्रयाभिमानी, यः जीवः
सः जाग्रदवस्थायां तैजसः इति, स्वप्नावस्थायां जाग्रदवस्थायां विश्वः इति, स्वप्नावस्थायां तैजसः इति, सुषुप्त्यवस्थायां प्राज्ञः इति च व्यवह्रियते। परन्तु एतासु तिसृषु अपि अवस्थासु एक एव आत्मा अनुस्यूतः वर्तते इति तु सर्वस्य निर्विवादम्। कुतः निर्विवादम्? योऽहं जागर्मि सोऽहमेव स्वप्नम् अनुभवामि, योऽहं स्वप्नम् अनुभवामि सोऽहं सुषुप्तिम् अनुभवामि इति प्रत्यभिज्ञा वर्तते। इति कृत्वा प्रत्यभिज्ञावशात् अनुस्यूतः तिसृषु अपि अवस्थासु अनुस्यूतः एकः आत्मा वर्तते इति ज्ञायते खलु। अनुस्यूतः त्रिषु अवस्थासु अनुस्यूतः कश्चन आत्मा इति। परन्तु एतासु तिसृषु अवस्थासु अनुस्यूतस्य तु आत्मनस्तु अभिमानो वर्तते। परन्तु एतासु तिसृषु अपि अवस्थासु अनुस्यूतः सन्नपि कश्चित् एताभिः तिसृभिः अवस्थाभिः अभिमानम् अप्राप्तोति वर्तते, स एव तुरीयः इत्युच्यते इति। परन्तु अयं यः अवस्थाभिः अभिमानमापन्नः, यः अवस्थाभिः अभिमानम् अनापन्नः, तयोर्भेदो वा इत्युक्तौ द्वौ आत्मानौ न, उभयोरपि एक एव। यदा अवस्थात्रयस्य अभिमानो मुच्यते, यद्रूपम् अवशिष्यते तदेव तुरीयम् इति व्यवह्रियते इति। तत्र द्वौ आत्मानौ इति भ्रमः न कर्तव्यः इति। अत अवस्थात्रयाभिमान, यदा एतादृश अवस्थात्रयाभिमानरहितः यः स एव तुरीयशब्देन, आत्मविज्ञानशब्देन, आत्मस्वरूपशब्देन च उच्यते इति स्थितिः। सः यः अवस्थात्रय अभिमानरहितः, अवस्थात्रय अभिमानवतः जीवात्माय अवस्थात्रय अभिमानवान् यः जीवात्मा संसारी, तदपेक्षया विलक्षणः असंसारी। कुतः? संसारो नाम अवस्थात्रयमेव। एताभिः तिसृभिः अवस्थाभिः यः मुक्तः सः तुरीयः, तदा सः अवश्यम् असंसारी एव भविष्यति। भवतु। तदर्थम् इदं माण्डूक्येऽपि अस्ति। जाग्रदवस्थायाम् अयं जीवात्मा कुत्र भवति? प्राज्ञशब्दाभिधः अयं जीवात्मा कुत्र भवति इत्युक्तौ मुण्डके माण्डूक्ये उक्तं जीवात्मा अयं प्राज्ञशब्दाभिधेयः अयं यः जीवात्मा दक्षिणेक्षिणि पुरुषो भवति, दक्षिणेक्षिणि भवति। दक्षिणे अतएव सः प्राज्ञः इत्युच्यते। अज्ञ अयं यः तैजसः, मया एतदर्थम् उच्यते तुरीयो नाम चतुर्थो नास्ति इति मम अभिप्रायः। चतुर्थो न, एतादृश एकः अनुस्यूतः आत्मा वर्तते इत्युक्तम्। तस्यैव आत्मनः यावत्पर्यन्तम् अभिमानो वर्तते, सः एव जाग्रन् स्वप्नम् अनुभवन् सुषुप्तिं च अनुभवति। यदा एताः अवस्थाः उपाधिभूताः नश्यन्ति, तदेव आत्मस्वरूपं तुरीयमित्युच्यते इत्यभिप्रायः। अतः तदा एव सः संसारिकारणभावात् असंसारी इत्युच्यते। इदानीं सः जाग्रदवस्थायां जीवात्मा प्राज्ञशब्दाभिधेयः कुत्र भवति? सः दक्षिणेक्षिणि भवति। तस्यैव पश्यन्तु, जाग्रदवस्थायां यदा दक्षिणेक्षिणि अयं जीवात्मा उपासकस्य दक्षिणेक्षिणि यदा अयं जीवात्मा प्राज्ञशब्दाभिधेयः प्रकटीभूतो भवति, आविर्भवति, तस्य इन्धः इति नामापि आगच्छति। कुतः? वस्तुतः तस्य प्राज्ञः इति नाम उक्तं, झटिति इन्धः इति परिवर्तितं। किमर्थम्? अस्य कारणं मया उक्तं। परोक्षप्रिया इव हि देवाः इति। यदा उपासना क्रियते, स्वकी जीवस्य उपासनमिदं, स्वकीयेन शब्देन उपासनं न कर्तव्यं। तस्यैव प्राज्ञशब्दाभिधेयस्य जीवस्य दक्षिणेक्षिणि अभिव्यक्तस्य तस्य इन्ध इति नाम्ना तस्य उपासनं कर्तव्यं। तस्यैव जीवात्मनः परमात्मा भिन्नस्य, तस्य जीवात्मनः
उपासनं कर्तव्यं तदा तस्य किं नाम इन्धः इति नाम भवति केचन तत्र इन्द्रशब्दमपि वदन्ति इन्द्रः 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 इत्यपि कश्चित् इन्द्रः इत्यपि वक्तुं शक्यते इति वदन्ति इदानीं प्राज्ञः जातः द्वितीयः स्थूलशरीराभिमानी विश्वः अथवा वैश्वानरः इदं जातं वा प्राज्ञः प्राज्ञ विश्व तैजस प्राज्ञतुर्य इत्युक्तं प्राज्ञा इति तृतीयावस्थायामेव गतम् कुत्र स्मः मया किञ्चित् अन्यथा उक्तं क्षम्यतां जाग्रदवस्थायां किञ्चित् मया प्राज्ञं त्यजतु मया किञ्चित् अन्यथा उक्तं जाग्रदवस्थायामेव दक्षिणेक्षिणि यदा अयं जीवात्मा आविर्भवति उपासकस्य जीवात्मा यद्यपि सर्वशरीरे वर्तते उपासकः दक्षिणेक्षिणि उपासकस्य दक्षिणेक्षिणि जीवात्मा वर्तते इति यदा उपासनं क्रियते तस्य प्राज्ञः इति नाम तस्य इन्द्रः इति नाम इन्द्रः इति वा इन्धः इति नाम वस्तुतः सः इन्धः परन्तु इन्द्रशब्देन सः व्यवह्रियते सः तैजसोऽपि नास्ति स विश्वोऽपि नास्ति विश्वः इति तु सर्वशरीरे सर्वस्मिन् शरीरे यः वर्तते सः जाग्रदवस्थायां सर्वस्मिन् शरीरे यः वर्तते सः विश्वः तैजसः इत्यादि शब्देन उच्यते इदानीं दक्षिणेक्षिणि यः अस्ति जीवात्मा तस्य इन्द्रः इन्धः इति नाम भवति इदानीं स्थूलशरीराभिमानी यः विश्वः अथवा वैश्वानरः विश्वः इति समष्टि व्यष्टिः वैश्वानरः इति समष्टिः समष्टिस्वरूपम् तत्र यदा स्थूलशरीराभिमानी तदा विश्वः इति वैश्वानरः इति यदा लिङ्गशरीराभिमानी स्वप्नद्रष्टा चेत् तैजसः इति सुषुप्त्यभिमानी चेत् प्राज्ञः इति व्यवह्रियते इदं भवतां ज्ञातमेव खलु यदा अयं सुषुप्त्यभिमानी भवति तस्य प्राज्ञः इति नाम यदा स्थूलशरीराभिमानी भवति स्थूलशरीरं कदा भवति जाग्रदवस्थायामेव खलु भवति इति कृत्वा स्थूलशरीरं कदा भवति जाग्रदवस्थायाम् इति कृत्वा तदा विश्वः इति वैश्वानरः इति लिङ्गशरीरभिमानी नाम स्वप्नः यदा भवति तदा तैजसः इति सुषुप्त्यभिमानी यदा भवति प्राज्ञः इति इत्युच्यते परन्तु यः विश्वः स एव खलु तेजसः सम्पन्नः तैजसः सम्पन्नः यः तैजसः स एव खलु इदानीं प्राज्ञः सम्पन्नः अर्थात् एक एव आत्मा विश्व तैजस प्राज्ञ भावं प्राप्य एतावता किमुक्तं भवति एक एव आत्मा विश्वभावम् एक एव आत्मा तैजसभावम् एक एव आत्मा प्राज्ञभावं लभते एतेषां भावान् एकैकस्य भावस्य उत्तरोत्तरस्य भावस्य पूर्वभावेषु प्रविलापनं क्रियते चेत् किम् अवशिष्यते चतुर्थमेकं शुद्धं परिशिष्यते खलु तदेव आत्मस्वरूपम् इति याज्ञवल्क्यः जनकम् उपदिदेश प्रविलापनम् इत्युक्ते नाशः प्रविलापनं नाम इदं न इति आत्मतत्त्वं न इति ज्ञानम् नेति नेत्यात्मा इत्युक्तं तद्वदेव उपसंहारः इति चिन्तितम् तदेव उक्तम् अभिमानरहित प्रत्यगात्मनि उत्तरोत्तर ज्ञानेन पूर्व ज्ञानानां यः उपसंहारः प्रविलापनं सः किमुच्यते उपसंहारः यः उच्यते उपसंहार एव अत्र प्रतिपाद्यते कुतः पूर्वस्मिन्नेव अध्याये नेति नेत्यात्मा उक्तः निषेधमुखेन अत्र आरब्धमस्ति अयं नेति नेत्यात्मा न दृष्टेर्द्रष्टारं पश्येः इत्यादिना दृष्टेः द्रष्टा द्रष्टुं न शक्यते इत्युक्तम् दृष्टेर्द्रष्टा दृश्यते चेत् द्रष्टा अन्यः वक्तव्यः इदं मया पूर्वमपि उक्तं खलु द्रष्टा इदानीं मां कश्चन पश्यति माम् अहं द्रष्टुं प्रभवामि वा न वा कुतः यदि मां द्रष्टुम् अहं प्रभवामि तर्हि मामिति कर्मणि कर्मस्थले आगतं तर्हि मम द्रष्टा कः मम द्रष्टा अहं नास्मि अहं तु ज्ञेये आगतः अन्ये एव वक्तव्यम् अन्यस्य ज्ञानं मम कथं भवति इति कृत्वा अहं न जानामि
इति कृत्वा परन्तु आत्मानन्दहम् अनुभवामि इति कृत्वा स्वरूपज्ञानम् इति वक्तव्यम् इति इदं सर्वं किमर्थमुच्यते तुरीयप्रतिपादनेन तस्य इदं सर्वम् अवश्यं वक्तव्यम् अन्य अग्रे तृतीयब्राह्मणं ज्योतिर्ब्राह्मणं मैत्रेयी ब्राह्मणम् आरभ्यते तस्य स्वयं ज्योतिष्ठं प्रतिपाद्यते आत्मनः स्वयं ज्योतिष्ठस्य प्रतिपादनस्य कः प्रसङ्गः इत्युक्तो न दृष्टेर्द्रष्टारं पश्येः इदं भवन्तः सर्वे उपासकाः एवं पृच्छन्ति आत्मानम् एवं प्रदर्शय हस्ते आमलकवत् प्रदर्शय इति भवन्तः वदन्ति तद् दर्शयितुं न शक्यते कुतः यः प्रदर्शयति स एव आत्मा स चेत् एवं प्रदर्श्यते प्रदर्शकः कः खलु आत्मा चेत् प्रदर्श्यते दृश्यो भवति तस्य द्रष्टा कः अन्यः तस्य द्वौ आत्मानो एकस्मिन् शरीरे न स्तः तर्हि तस्य दृश्यत्वं नास्ति चेत् दृश्यत्वाभावे तस्य ज्ञानम् आत्मा अस्ति इति कथं भवता ज्ञातम् तस्य कर्मत्वे विरोधः अकर्मत्वे ज्ञानं कथं तस्य कर्मत्वम् उच्यते चेत् कर्ता आत्मापेक्षया अन्यः कर्ता घटम् अहं जानामि इत्यत्र घटापेक्षया अहं विलक्षणः तर्हि अहं जानामि अहं पदार्थम् अहं जानामि चेत् अहं पदार्थापेक्षया यः जानामि सः अन्य एव भवेत् सः अन्यः न भवितुमर्हति खलु माम् अहं जानामि खलु उभयोः एकत्वे कर्मकर्तृविरोधः एकमेव कर्म एकमेव कर्तृ न भवति इति कृत्वा तस्य स्वयं ज्योतिष्ठमेव वक्तव्यम् तस्य तद्वक्तुमेव तृतीयं तदर्थं याज्ञवल्क्येन उपोद्बलकरूपेण किम् उक्तं याः अवस्थाः पश्यसि संसारकाले तादृश अवस्थासु अभिमानवान् जीवः तादृशे अभिमाने तादृशीषु अवस्थासु अभिमाने नष्टे यत् स्वरूपं कुर्यात् अवशिष्यते तत् केनापि ज्ञातव्यं नास्ति कुतः तत् कथं ज्ञायते इतर निषेधे सति स्वयं भासते तर्हि यदि स्वयं स्वप्रकाशं यदि इदानीं किमर्थं न भासते इत्युक्तौ तद् आच्छन्नं वर्तते आवृतं वर्तते अज्ञानेन आवृतं वर्तते इदानीं किं कर्तव्यं नेद् न इदं न इदं न इदं न इदं न नेति नेति इति निषेधे सति स्वप्रकाशं स्वयं भासते तद्धानार्थम् अस्माभिः किमपि न कर्तव्यं स्वयं भासते एव परन्तु स्वयं भासकस्यापि तस्य आवरणमस्ति खलु आवरणनाशः कथं कर्तव्यः जीवादिस्वरूपज्ञानेन प्रथमं जीवो नाम कः इति ज्ञातव्यं जीवे ज्ञाते जीवः अवस्थात्रयवर्तया भाति ते ताच अवस्थाः वास्तविकाः न सन्ति ताः अवस्थाः केवलम् अविद्यया कल्पिताः पश्यन्तु यदा ताः अवस्थाः निर्गताः भवन्ति पूर्व अवस्थासु उत्तरोत्तराः अवस्थाः यदा प्रविलाप्यन्ते यदा तुरीयम् अवशिष्यते तदेव शुद्धं तत् स्वप्रकाशं तस्य ज्ञानार्थं तु प्रयासः न कर्तव्यः तद्भान प्रतिबंधकत्वेन यद्यद् अवशिष्यते तद्मोहान्ध पटं व्यवच्छेदाय एव अस्माभिः प्रयासः कर्तव्यः इति अस्य अध्यायस्य सारो वर्तते इतोपि तदेव उच्यते इदमेव उच्यते तत् तुरीयं यदात्मोच्यते तत् ज्ञानेन्द्रियैर्वा कर्मेन्द्रियैर्वा न गृह्यते अथवा न शिथिलीभवति केनापि न संगतं भवति केनापि संगमनार्थं तु तस्मिन् क्रिया अपेक्षते तस्मिन् क्रिया नास्ति क्रियावत्वे तस्य अनित्यत्व प्रसंगः तद् अवस्थात्रयं नास्ति अतः अवस्थात्रयं यतः तत् ज्ञानेन्द्रियैर्वा कर्मेन्द्रियैर्वा न गृह्यते यदि कर्मेन्द्रियैः ज्ञानेन्द्रियैः तद् गृह्येत तस्य द्रष्टा अन्यः वक्तव्यः एकस्मिन् शरीरे द्वौ आत्मानौ स्यातां तद्विरुद्धम् भवतु एकस्मिन् शरीरे द्वौ आत्मानौ स्याताम् इति भवन्तः अर्थं कुर्वन्ति चेत् तर्हि महान् क्लेशः किं भवति एकस्मिन् शरीरे द्वौ आत्मानौ इदानीम् अनिरुद्धस्य आत्मनि द्वौ आत्मानौ एकः प्रेतात्मा एकः भूतात्मा इति नाम करोतु किं करोति प्रेतात्मा वदति पाठं पठतु भूतात्मा वदति पाठं पठ प्रेतात्मा आगत्य वदति न मा पठ क्षणाभ्यन्तरे एकस्मिन् एककालावच्छेदेन द्वयोरपि आत्मनोः ज्ञशक्तिरस्ति एवं मनः भवत्येव खलु इति गच्छति
यदा गच्छति खलु एकः आत्मा गच्छति एकः आत्मा न गच्छति इति वक्तव्यं तत् सम्भवति वा न सम्भवति एकः आत्मा चिन्तयति अहं गच्छामि इति एकः आत्मा चिन्तयति न गच्छामि इति इदानीम् अनेन गन्तव्यं वा न गन्तव्यं वा निश्चयो न स्यात् अतः एकस्मिन् शरीरे अतः अस्य तुरीयात्मस्थिति सम्पादनार्थं यः तुरीय आत्मस्थितिं यः सम्पादयति सः भयान् मुच्यते भवान् भीतोऽसि हे जनक अभयं न प्राप्तोऽसि एतावता कुतः आत्मज्ञानोऽसि न ज्ञातवानसि आत्मतत्त्वं न ज्ञातवानसि अपि तु जिज्ञास्यमानोऽसि जिज्ञासा ज्ञातुमिच्छैव वर्तते न तु ज्ञातवानसि इति कृत्वा भयवशात् आत्मतत्त्वं पृष्टवान् यः एतादृशम् आत्मतत्त्वं तुरीय स्थितिं सम्पादयति तस्य भयं न भवति अभयमेव भवति इदं तुरीय स्थितिरे इयं या तुरीया स्थितिः सर्वमानवैः प्राप्य गम्यस्थानं वर्तते सर्वत्र मुक्तं खलु अत्र प्रमाणानां व्यापारः अज्ञाननिवृत्तावेव कर्तव्यं तत् स्वतः प्रकाशं तत्साधनार्थं परमात्मज्ञानार्थम् अत्र किमपि कर्तव्यं नास्ति तच्च परमात्मज्ञानं नित्यशुद्धमुक्तस्वभावं येन कारणेन यया अविद्यया तत् तिरोहितं वर्तते तद् अविद्यानाशार्थमेव अस्माभिः प्रयासः कर्तव्यः यदा अविद्यानाशः क्रियते तत् स्वतः प्रकाशं स्फुरति इति उक्त्वा विरराम अनेन कूर्चब्राह्मणं समाप्तम् कदाचित् पुनः याज्ञवल्क्यः जनकम् आगतवान् इदानीं सर्वाण्यपि ब्राह्मणानि युगपत् न भवन्ति याज्ञवल्क्य जनकयोः मैत्री वर्तते कृत्वा कदाचित् पुनः एकवारं याज्ञवल्क्य जनकयोः मेलनं जातं तदा योगक्षेमविचारादिकं कृत्वा आध्यात्मिकप्रसङ्गे तयोः अयमेव स्वभावः किञ्चित् कालं भाषणं कुर्वन्ति झटिति आध्यात्मिकप्रसङ्गे गच्छन्ति तद् तयोः आध्यात्मिकसम्भाषणम् आरब्धं किञ्चित् कालपर्यन्तं उभयोः कर्मविषये विचारः प्रवृत्तः कर्मविषये सर्वदा इदमेव न कर्मविषये किञ्चित् कालपर्यन्तं जनकयाज्ञवल्क्ययोः कर्मविषये किञ्चित् उपासनाविषये तयोः विचारः कृतः इदानीं क्रमेण विज्ञाने प्रविष्टाः नाम परमार्थतत्त्वे प्रविष्टाः एतावता अनेन जनकेन यः वादः विवादः यः चलति तेन अत्यन्तं सन्तोषो जातः कस्य याज्ञवल्क्यस्य अत्यन्तं निपुणोऽस्ति समीचीनान् प्रश्नान् पृच्छसि कर्मविषये उपासना विषये सम्यक् प्रतिपादयति तेन परमा गुरुस्थानीयः अयं याज्ञवल्क्यः परमं मोदम् अवाप्य एवं वदति वरं दास्यामि ते इति वरं दास्यामि एकं वरं वृणीष्व इति पृच्छति तदा जनकः वदति तर्हि इदानीं न पृच्छामि यदा मम अपेक्षा भवति तदा अहं त्वां वरं पृच्छामि इत्युक्तवान् परन्तु विचारस्तु स्खलति इदानीं मध्ये अत्यन्तं तेन इदानीं इदं मध्ये किमर्थमुच्यते कथा इत्युच्यते चेत् अयं यः जनक याज्ञवल्क्ययोः संवादः अत्यन्तं रमणीयः इति बोधयितुम् अयं कथा प्रसङ्गः मध्ये जनकः तादृशान् योग्यान् प्रश्नान् पृच्छति तेन सन्तुष्टः सन् अयं किं वदति तव वरं दास्यामि इति उक्तवान् अयमपि इदानीं विषयान्तरे अयं वरं ददामि इत्युक्तवान् वयं ददामि चेत् विषयान्तरे गच्छति सः इदानीं मम अर्जेण्ट् 10 कोटिरूप्यकम् अपेक्षते पृष्टवान् चेत् तत्रैव मनः गच्छति इति कृत्वा यदि भवान् वरं ददामि अवोचः परन्तु तत् मम यदा अपेक्षते तदा चिन्तयामः इदानीं कुत्र स्मः विद्याप्रसङ्गे स्मः तत्त्वचिन्तने स्मः तत्त्वचिन्तनमेव कुर्मः इति उक्तं कुतः विजातीयज्ञानग्रहणे इदानीं अपेक्षितः यः विषयः सः नश्यति इति कृत्वा तेन किमुक्तं यदा अपेक्षते तदा वरं वृणामि प्रकृते विचारमेव कुर्मः आत्मविषये विचारमेव कुर्मः इति जनकम् आत्मवस्तुनम् उद्दिश्य आत्मवस्तु स्वीकृत्य एव भवता विशेषाः वक्तव्याः इति जनकः याज्ञवल्क्यं पृच्छति तदा पूज्यः यः आत्मा याज्ञवल्क्यः सः इदानीं ज्योतिर्ब्राह्मणं वक्तुम् आत्मविषये खलु विशेषः पृष्टः आत्मविषये खलु विशेषः पृष्टः इति कृत्वा
पूर्वप्रक्रान्तप्रकरणमपि याज्ञवल्क्यः स्मरति स्मरति इति कृत्वा तत्र उक्त सोऽपि जनकोऽपि सामान्यशिष्यो नास्ति अग्रिमविषयं वक्तुम् आरभे कः याज्ञवल्क्यः एवं न सः याज्ञवल्क्यस्तु योग्यः अस्ति अतः अत्र स्थापयामः श्वः सायङ्काले पुनः ओम शांति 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 हरि ओम तत्सत् श्री रामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।